अथ नानागमस्थलम् परस्य ज्ञानचिह्हानि परस्य ज्ञानचिह्हानि यानि सन्ति शरीरिणा यानि सन्ति शरीरिणा तानि ज्ञानागमत्वेन तानि ज्ञानागम प्रवर्तन्ते विमुक्तये प्रवर्तन्ते विमुक्तये भावेन किं फलं पुंसा भावेन किं फलं पुंसा कर्मणा वा किमिष्यते कर्मण ष्यते भावकर्म समायुक्तम् भावकर्म समायुक्तं ज्ञानमेव विमुक्तिदम् ज्ञानमेव विमुक्तिदम् केवलं कर्म मात्रेण केवलं कर्म, के कर्म मात्रेण के जन्म कोटिशतैरपि जन्म कोटिशतैरपि नात्मनां जायते मुक्तिः नात्मनां जायते मुक्तिः ज्ञानं मुक्तेर्हि कारणम् ज्ञानम् मुक्तेर्हि कारणं ज्ञानहीनं सदा संसारकारणम् तदेव ज्ञानयोगेन तदेव ज्ञानयोगेन संसारविनिवर्तम् संसारविनिवर्ततम् फलं क्रियावतां पुंसां फलं क्रियावतां पुंसां स्वर्गाद्यं नश्वरं यतः स्वर्गाद्यं नश्वरं यतः तस्मात् स्थायि फल प्राप्त्यै तस्मात् स्थायि परप्राप्त्यै नानमेव समभ्यसेत् ज्ञानमेव समभ्यसेत् शास्त्राभ्यासादि यत्नेन शास्त्राभ्यासादि यत्नेन सद्गुरोपदेशतः सद्गुरो शतः ज्ञानमेव समभ्यस्येत् ज्ञानमेव समभ्यस्येत् किमन्येन प्रयोजनम् किमन्येन प्रयोजनम् ज्ञानं परशिवाद्वैता ज्ञानं परशिवाद्वैता परिपाकविनिश्चयः परिपाकविनिश्चयः येन संसारसम्बन्ध येन संसारसम्बन्ध विनिवृत्त र्भवेत्सता विनिवृत्तिर्भवेत्सताम् शिवात्मकमिदम् सर्वम् शिवात्मकमिदम् सर्वम् शिवादन्यन्न विद्यते शिवादन्यन्नन्न विद्यते शिवोऽहमिति या बुद्धिः शिवो ति या बुद्धिः तदेव ज्ञानमुत्तमम् तदेव ज्ञानमुत्तमम् अन्धो यथा पुरस्थानि अन्धो यथा पुरस्थानि वस्तूनि च न पश्यति वस्तूनि च न पश्यति ज्ञानहीनस्तथा देहि ज्ञानहीनस्तथा देहि नात्मस्थं वीक्षते शिवम् नात्मस्थं वीक्षते शिवम् शिवस्य दर्शनात् पुंसा शिवस्य दर्शनात् पुंसा जन्मरोगनिवर्तनम् जन्मरोगनिवर्तनम् शिवदर्शनमप्याहुः शिवदर्शनमप्याहुः सुलभं ज्ञान सुलभं सुलभम् ज्ञान चक्षुषाम् दीपं विनायथा दीपं विना यथा गेः नान्धकारो निवर्तते नान्धकारो निवर्तते नानं विना तथा चित्ते नानं विना तथा चित्ते मोहोऽपि न निवर्तते मोहोऽपि न निवर्तते इति नानागमस्थलम्